ओम श्री गुरुभ्यो नमः। हरि ओम। ओम ब्रह्ममेतु मां मधुमेतु मां ब्रह्ममेव मधुमेतु माम्। अद्यानो देव सविता प्रजावत्साभिः सौभगम् परादुष्पत्नियगुं सुवा विश्वानि देव सवितर्दुरितानि परासुवा यद्भद्रन्तन्न आसुवा मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वीर्णः सन्त्वौषधीः मधुनक्तमुतो शशि मधुमत्पार्थिमधुं व्रजः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमातुमस्तु सूर्यः माध्वीर्गावो भवन्तु नः य इदं त्रिषु पर्णमयाचितं ब्राह्मणाय दद्यात् ब्रह्महत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिषु पर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पन्तिं पुनन्ति। ॐ ब्रह्ममेधया मधुमेधया ब्रह्मवेव मधुमेधया ब्रह्मादेवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां श्येनो गृध्नानागुस्वधर्वनानागुं सोमः पवित्रमर्त्येति रेभन् हगुंसः शुचिषद्वसुरन्तरिक्षसद्धोगावे दिशदतिथिर्दुरोणसत् दृषद्वरसदृतसद्व्योमसदब्जागोचारुतजा अद्रिचारुतं बृहत् रुचेत्वा समित्स्रवन्ति सरितो नथेनः अन्तर्हृदा मनसा पूयमानाः घृतस्य धारा अभिचाकसीमि हिरण्ययो वेतसो मध्यासाम् तस्मिन् सुपर्णो मधुकृत्कुला ईभजन्नास्ते मधुदेवताभ्यः तस्यासते हरयः सप्ततीरे स्वधां दुहाना अमृतस्य धारः य इदं त्रिषु पर्णमयाचितं ब्राह्मणाय दद्यात् भ्रूणहत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिषु पर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति। ॐ न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकन्निहितं गुहायां बिभ्राजते तद्यतयो विशन्ति वेदान्तविद्यानसनिश्चुतार्थाः सन्न्यासयोगा जगयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे दह्रन्निपापं परमेश्मभूतं यत् पुण्डरीकं पुरमध्यसद्गुस्थम् तत्रापि दह्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनः स यः परः स महेश्वरः।